अथ दशमोऽध्याय ध्यानम्। उत्तप्तहे मरुचिरां रविचन्द्रवह्नि नेत्रां धनुश्शरयुताङ्कुशपाशशूलं रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपां कामेश्वरीं यदि भजामि धृतेन्दुलेखाम्। ॐ ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंमितं हन्यमानं बलं चैव शुम्भः क्रुद्धोऽब्रवीद्वचः बलाबले पाददुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यय सेयातिमानिनी। देव्युवाच एकवाहं जगत् यत्र द्वितीया का ममापरा पश्य तादुष्टमय्येव विशन्तो मद्विभूतयः। ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयं तस्या देव्यास्तनो जग्मुरेकेवासीत तदाम्बिका। देव्योवाच अहं विभूतया बहुभिरिह रूपैर्यदा स्थिता ततः संहयतं मयैकेव तिष्ठाम्याजोऽस्थिरो भव। ऋषिरुवाच ततः प्रवर्व्रते युद्धं देव्याः शुम्भस्यचोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणं शरवर्षेः शीतेः शस्त्रेश तथा शस्त्रेश चैव दारुणैः तयोर्युद्धमभूद्भूयः सर्वलोकभयङ्करं दिव्यान्यस्त्राणि शतशो मुमुचेयान् यथाम्बिका बभञ्जता निदेतयेन्द्रस तत्प्रतिघातकर्तृभिः मुक्तानि ते न चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलिलयेवोग्र हुङ्कारोच्चारणादिभिः ततः शर्षतिर्देवी माच्छादय तसोऽसुरः सापि तत्कुपिता देवी धनुश्चेच्छेदचेषुभिः छिन्ने धनुषदित्येन्द्रस तथा शक्तिमथाददे चिच्छेददे विचक्रेण तामप्यस्य करे स्थितां। ततः खड्गमुपादाय शतचन्द्रं च भानुमत अभ्यधावत तदा देवीं दैत्यानाम दीपेश्वरः तस्यापतत एवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तेः शीतेर्बाणेश चर्मचार्ककरामलं हताश्वस तदा दैत्यस छिन्नधन्वा विसारथिः जग्राहमुद्गरं घोरमम्बिकानि धनोदयतः चिच्छेदाप ततस्तस्य मुद्गरं निशितेः शिरेः तथापि सोऽघोयधावत्तां मुष्टिमुद्यं यवेगवान् स मुष्टिं पातयामास हृदयेदेत्यपुङ्गवः देव्यास तं चापि सा देवी तलेनोरस्यताड्यत तलप्रहाराभिहतो निपपात महीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रग्रहयो चेर्देवीं गगनमास्थितः तत्रापि सा निराधारा युध्येते न चण्डिका नियुद्धं खे तदा दैत्यश्च
चण्डिका च परस्परं चक्रतु प्रथमं सिद्ध मुनिविस्मयकारकं ततो नियुद्धं सुचिरं कृत्वा तेनां विकासः उत्पात्य भ्रामयामास चिक्षेपधरणितले सक्षिप्तोधरणिप्राप्य मुष्टिमुद्यं यवेगितः अभ्यधावतदुष्टात्मा चण्डिकानि धनेच्छया तमायान्तं ततो देवी सर्वदेत्य जनेश्वरं जगत्यां पातयामास भित्त्वा शूले न वक्षसि स गतासुः पपातोवर्यां देवी शूलाग्रवीक्षतः चालयन् स कलां पृथिवीं साबधिदभीपां सपर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगतसवासथ्ययमतिवाप निर्मलं च भवन्नभः उत्पातमे गहासोल्काये प्रागा समस्ते शमं ययुः सरितोमार्गवाहिन्यस्तथा समस्तत्रपातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वाललितं जगुः अवादयामास तथैवान्ये नन्द्रातृश्चाप्सरोगणाः बभूः पुण्यास्तथा वाताः सुप्रभो अभूद दिवाकरः जज्वलुक्षाङ्गनयः शान्ताः शान्तादिग्जनितस्वनाः ॐ जय जय मार्कण्डेय पुराणे सामर्णिके मनोन्तरे सत्या सन्तु यजमानस्य कामाः इति 10मोऽध्यायः।